ॐ अथ अवधूतोपनिषत्। ॐ अथ सांकृतिर्भगवन्तमवधूतं दत्तात्रेयं परिसमेत्य प्रयच्छ भगवंशोऽवधूतस्तस्य का स्थितिः किं लक्ष्म किं संसरणमिति तं होवाच भगवान् दत्तात्रेयः परमकारुणिकः। ॐ अक्षरत्वाद्वरेण्यत्वाद् भूतसंसारबन्धनात् तत्त्वमस्यादिलक्ष्यत्वादवधूत इतीर्यते। यो विलङ्घ्याश्रमास्वर्णानात्मन्येव स्थितः सदा अतिवर्णाश्रमी योगी अवधूतः स कथ्यते। तस्य शिरः प्रियः कृत्वा मोदो दक्षिणपक्षकः प्रमोद उत्तरः पक्ष आनन्दो गोष्पदायते। गोपालसदृशं शीर्षे नापि मध्ये न चाप्यधः ब्रह्मपुच्छं प्रतिष्ठेति पुच्छाकारेण कारयेत्। एवं चतुष्पथं कृत्वा ते यान्ति परमां गतिं न कर्मणा न प्रजया न धनेन त्यागेनैके अमृतत्वमानशुः। स्वैरं स्वैरविहरणं तत्संसरणं साम्बरा वा दिगम्बरा वा न तेषां धर्माधर्मौ न मेध्यामेध्यौ सदा साङ्ग्रहण्येष्ट्याश्वमेधमन्तर्यागं यजते स महामखो महायोगः कृत्स्नमेतच्चित्रं कर्म स्वैरन्न विगावेत्तन्महाव्रतं न स मूढवल्लिप्यते यथा रविः सर्वरसान् प्रभुङ्क्ते हुताशतश्चापि हि सर्वभक्षः तथैव योगी विषयानुभुङ्क्ते न लिप्यते पुण्यपापैश्च शुद्धः। आपूर्यमाणमजलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामा प्रविशन्ति सर्वे न शान्तिमाप्नोति न कामकामी न निरोधो न चोत्पत्तिर्न च बन्धो न च साधकः न मुमुक्षुर्न वै मुक्त इत्येषा परमार्थता। ऐहिकामुष्मिकव्रातसिद्ध्यै मुक्तेश्च सिद्ध्ये बहुकृत्यं पुरा स्यान्मे तत्सर्वमधुना कृतं तदेव कृतकृत्यत्वं प्रतियोगिपुरःसरम् अनुसन्दधते वायमेवं तृप्यति नित्यशः दुःखिनोऽज्ञाः संसरन्तु कामं पुत्राद्यपेक्षया परमानन्दपूर्णोऽहं संसरामि किमिच्छया अनुतिष्ठन्तु कर्माणि परलोक इयासवः सर्वलोकात्मकः कस्मादनुतिष्ठामि किं कथम् व्याचक्षतान्ते शास्त्राणि वेदानध्यापयन्तु वा येत्राधिकारिणो मेदु नाधिकारो क्रियत्वतः निद्राभिक्षे स्नानशौचे नेच्छामि न करोमि च दृष्टारश्चेत्कल्पयन्तु किं मे स्यादन्यकल्पनात् गुञ्जापुञ्जादिदह्येत नान्यारोपितवह्निना नान्यारोपितसंसारधर्मानैवमहं भजे। शृण्वन्त्वज्ञातत्वास्ते जानन् कस्मात् शृणोम्यहं मन्यन्तां संशयापन्ना न मन्येऽहमसंशयः विपर्यस्तो निदिध्यासे किं ध्यानमविपर्यये देहात्मत्वविपर्यासं न कदाचिद् भजाम्यहम् अहं मनुष्य इत्यादि व्यवहारो विनाप्यमुं विपर्यासं चिराभ्यस्त वासनातोऽवकल्पते आरब्धकर्मणि क्षीणे व्यवहारो निवर्तते कर्मक्षये त्वसौ नैव शाम्ये ध्यानसहस्रतः विरलत्वं व्यवहृते रिष्टं चेद्ध्यानमस्तु ते बाधिकर्मव्यवहृतिं पश्यन् ध्यायाम्यहं कुतः विक्षेपो नास्ति यस्मान्मे न समाधिस्ततो मम विक्षेपो वा समाधिर्वा मनसः स्वाद्विकारिणः नित्यानुभवरूपस्य कोमेत्रानुभवः पृथक् कृतं कृत्यं प्रापणीयं प्राप्तमित्येव नित्यशः व्यवहारो लौकिको वा शास्त्रीयो वान्यथापि वा ममाकर्तुरलेपस्य यथारब्धं प्रवर्तताम् अथवा कृतकृत्येऽपि लोकानुग्रहकाम्यया शास्त्रीयेणैव मार्गेण वर्तेऽहं मम का क्षतिः देवार्चनस्नानशौच भिक्षादौ वर्ततां वपुः वाक्तत्पठत्वाम्नायमस्तकं विष्णुं ध्यायतु धीर्यद्वा ब्रह्मानन्दे विलीयतां साक्ष्यहं किञ्चिदप्यत्र न कुर्वे नापि कारये कृतकृत्यतया तृप्तः प्राप्तप्राप्यतया पुनः तृप्यन्नेवं स्वमनसा मन्यते सौ निरन्तरं धन्योऽहं नित्यं स्वात्मानमञ्जसा वेद्मि धन्योऽहं ब्रह्मानन्दं विभाति ये स्पष्टं धन्योऽहं दुःखं सांसारिकन्न वीक्षेद्या
धन्योऽहं स्वस्याज्ञानं पलायितं क्वापि धन्योऽहं कर्तव्यं मे न विद्यते किञ्चित् धन्योऽहं प्राप्तव्यं सर्वमन्त्रसम्पन्नं धन्योऽहं तृप्तेर्मे कोपमा लोके धन्योऽहं धन्यः पुनः पुनर्धन्यः अहो पुण्यं फलितं दृढम् अस्य पुण्यस्य सम्पत्तेरहो वयम् अहो ज्ञानमहो सुखम् अहो शास्त्रमहो गुरुरहो गुरुः इति य इदमधीते सोऽपि कृतकृत्यो भवति सुरापानात् पूतो भवति स्वर्णस्तेजात् पूतो भवति ब्रह्महत्यात् पूतो भवति कृत्यात् पूतो भवति एवं विदित्वा स्वेच्छाचारपरो भूयादों सत्यमित्युपनिषतु ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः